नमस्ते प्रिय प्रेक्षकः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः दशमः श्लोकः अहमत्र पठामि। वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूताः मद्भावमागताः। अथ श्लोकस्य पदच्छेदः। वीतरागभयक्रोधाः मन्मया माम् उपाश्रिताः बहवः ज्ञानतपसा पूताः मद्भावम् आगताः। अनन्तरं श्लोकस्य अन्वयः। वीतरागभयक्रोधाः मन्मया माम् उपाश्रिताः ज्ञानतपसा पूताः बहवः मद्भावम् आगताः। अन्ते श्लोकस्य सारांशस्य भगवान् कृष्णः अर्जुनं प्रति इत्थम् उपदिशति। भो अर्जुन, रागभयक्रोधादीन् उपेक्ष्य लीनया मनसा मामेव आश्रित्य ज्ञानेन तपसा परिपूताः बहवः भक्ताः मम आत्मसाक्षात्कारभावे विलयं प्राप्ताः सन्ति। धन्यवादः।